नेपालदेशस्य राजधान्यां काठमाण्डुनगरे 9दशं विश्वसंस्कृतसम्मेलनं प्रवर्तमानमस्ति। 5 दिवसीयस्य एतस्य विश्वसंस्कृतसम्मेलनस्य वैशिष्ट्यविषये केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिना सह संवादं साधितवान् अस्माकं वार्ताहरः डॉ नारायणदत्तमिश्रः। अवलोकयन्तु साधितं संवादांशम् एतम्। 19 विश्वसंस्कृतसम्मेलनस्य अनुषंगेण अद्य तावत् अस्मत्समक्षं राजते केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः श्रीनिवासवर्खेटिवर्यः, यः स्वयं वस्तुतः आयोजकेषु अन्यतमः एतस्य विश्वसंस्कृतसम्मेलनस्य। महोदय, अहं ज्ञातुकामः यत् वस्तुतः केन्द्रीयसंस्कृतविश्वविद्यालयेन यत् आयोजनम् अत्र विधीयमानं तत्र नाम अनेकानि विशिष्टानि अपि सत्राणि अपि भवेयुः। 5 दिवसीयः वस्तुतः एषः कार्यक्रमः। तर्हि ज्ञातुकामः यत् अत्र किम् अतिविशिष्टं नाम सत्रम्? केन्द्रीयसंस्कृतविश्वविद्यालयः प्रतिवर्षम् अन्ताराष्ट्रीयमञ्चे शास्त्रार्थविचारान् प्रस्तावयितुम् एकां गोष्ठीम् आरचयति। अस्मिन् वर्षे विशेषतः महिलाशास्त्रार्थगोष्ठी अस्माभिः समायोजिता। प्रथमवारं प्रायशः अन्ताराष्ट्रीयमञ्चे बालिकाः महिलाश्च शास्त्रार्थान् प्रस्तुवन्ति। पूर्वम् एतद्विषये विचारः आसीत्। भारतदेशे संस्कृताध्ययनक्षेत्रे महिलानां योगदानं किमिति अन्ताराष्ट्रीयमञ्चे ज्ञानं नासीत्। एतन्मुखेन प्रायशः प्रथमवारं महिलावाक्यार्थगोष्ठीद्वारा अन्ताराष्ट्रीयविद्वांसः अवगच्छन्ति भारते महिलाध्ययनं कथं वर्तते इति। अतः तत्र भारतात् कति नाम विशिष्टाः नाम जनाः संस्कृतकार्यक्रमे नाम सहभागित्वेन अत्र आगच्छन्ति? वस्तुतस्तु स्वेच्छया स्वयमेव जनाः अत्र अस्मिन् अन्ताराष्ट्रीयसम्मेलने भागं गृहीतुम् आगताः। तथापि भारतसर्वकारस्य प्रतिनिधिरूपेणापि केन्द्रसर्वकारस्य प्रतिनिधिरूपेणापि बहवः संस्कृतक्षेत्रस्य विशिष्टाः विद्वांसः केचन, विशिष्य संस्कृतविश्वविद्यालयानां कुलपतयः, भारतस्य विश्वविद्यालयेषु यत्र यत्र प्रसिद्धाः विभागाः सन्ति, दिल्ली, JNU, मुम्बै विश्वविद्यालयः, हैदराबाद विश्वविद्यालयः, चेन्नै विश्वविद्यालयः, एवं प्रसिद्धानां विश्वविद्यालयानां प्रमुखाः अपि अत्र विराजन्ते। एते सर्वेपि वस्तुतः भारतस्य प्रतिनिधिरूपेण अत्र समागताः सन्ति। केन्द्रीयसंस्कृतविश्वविद्यालयद्वारा एते आहूताः सन्तः 40 विद्वांसः आचार्याः अत्र विराजन्ते। वैदेशिकाः अपि नाम एवं बहवः वैदेशिकाः अपि आगताः। ते केचन वैदेशिकाः भारतमपि आगत्य विशिष्य भारते केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरेष्वपि ते प्रचरिष्यन्ति। एषा अपि योजना अत्र वर्तते सहैव। पुनश्च भारतसर्वकारस्य साहाय्येन अस्मिन् पर्याये 400 नानाविषयकविद्वांसः शोधच्छात्राश्च अस्माभिः समानीताः सन्ति। अयमपि विशेषः। अस्तु, तर्हि एते आसन् तत्र कुलपतिवर्याः। महोदयैः तावत् विज्ञापितं यत् वस्तुतः महिलोत्थानं शास्त्रोत्थानपुरस्सरम् अत्र नाम विश्वसंस्कृतसम्मेलने जायमानमस्ति। अथ अनेके गणमान्याः भारतीयाः वैदेशिकाः अपि अत्र उपस्थिताः सन्ति, यैः नाम अखिले अपि जगति संस्कृतस्य प्रसारः अस्ति, साम्प्रतम् इतोपि स्यात् इति अत्र एते परिभावयन्तः सन्ति। अहं तावत् दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DT न्यूज़ इत्येतदर्थम्।